कुटुम्बानां यजमानात्मगोत्रोद्भवस्य यजमानात्मगोत्रोद्भवस्य गन्धेश्वर गोत्रोद्भवस्य अंजहियानामदेशवेदस्य महेश्वरनामदेशस्य ईश्वरप्रसादनामदेशस्य राजेन्द्रप्रसादनामदेशस्य शान्तिनामदेशस्य रघुराम प्रसादनामदेशस्य श्रीलक्ष्मीनामदेशस्य रारामदेशस्य समुद्रस्य समरवासवेदबान्धवस्य सह कुटुम्बानां यजमानात्मगोत्रोद्भवस्य मृदुलगोत्रोद्भवस्य रवीन्द्ररेड्डिनामदेशस्य क्षानामदेशस्य विनाशरेड्डिनामदेशस्य साई लक्ष्मीदेवनामदेशस्य यारभानामदेशस्य समरवासवेदस्य सह कुटुम्बानां यजमानात्मगोत्रोद्भवस्य चरकुलगोत्रोद्भवस्य देवेन्द्ररेड्डिनामदेशस्य जयश्रीनामदेशस्य विजयश्रीनामदेशस्य चित्तकण्ठीनामदेशस्य यजमानात्मनामदेशस्य समुद्रस्य समरवासवेदबान्धवस्य सह कुटुम्बानां यजमानात्मगोत्रोद्भवस्य पुन्नोलगोत्रोद्भवस्य श्रीधरेड्डिनामदेशस्य माधवीनामदेशस्य शौनकरेड्डिनामदेशस्य सकिलानामदेशस्य यजमानात्मनामदेशस्य सुकुमारनामदेशस्य समुद्रस्य समरवासवेदबान्धवस्य सह कुटुम्बानां गोत्रोद्भवस्य कार्यगोत्रोद्भवस्य विनयचन्द्रनामदेशस्य कान्ताभाईनामदेशस्य समुद्रस्य समरवासवेदबान्धवस्य सह कुटुम्बानां यजमानात्मगोत्रोद्भवस्य वरिष्ठगोत्रोद्भवस्य वेङ्कटेश्वरराजनामदेशस्य वेदस्वान्तीनामदेशस्य पत्नीनामदेशस्य यजमानात्मनामदेशस्य रामलक्ष्मणानामदेशस्य समुद्रस्य समरवासवेदबान्धवस्य सह कुटुम्बानां यजमानात्मगोत्रोद्भवस्य नैरल्यगोत्रोद्भवस्य राजशेखरनामसमेतस्य गीष्मनामदेशस्य समुद्रस्य समरवासवेदबान्धवस्य सह कुटुम्बानां यजमानात्मगोत्रोद्भवस्य चक्रवालगोत्रोद्भवस्य समेतस्य गीष्मनामदेशस्य दिव्यनामदेशस्य समुद्रस्य समरवासवेदबान्धवस्य सह कुटुम्बानां यजमानात्मगोत्रोद्भवस्य माविडोलगोत्रोद्भवस्य सुधाकरेड्डिनामदेशस्य सुनीतानामदेशस्य वंशीधररेड्डिनामदेशस्य शिरीषानामदेशस्य मान्विकनामदेशस्य ध्रुवांशनामदेशस्य समुद्रस्य समरवासवेदबान्धवस्य सह कुटुम्बानां कालीजनश्चराणां गोत्रेभ्यस्तनामदेशस्य धर्मपत्स्य अथान्दवस्य सह अस्माकं सह कुटुम्बानां क्षेम स्थैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं मनोवाञ्छितं फलसिद्ध्यर्थं पुत्र पौत्र व्यापार सकल अभिवृद्ध्यर्थं सर्वदोष निवृत्ति अर्थं इष्टदेवता कुलदेवता ग्रामदेवता परिपूर्णता अनुग्रह कटाक्ष सिद्ध्यर्थं लक्ष्मी देवता परिपूर्णता अनुग्रह कटाक्ष सिद्ध्यर्थं मम कालनी संकष्ट हर महागणपति क्षेत्रस्य महागणपति देवता सिद्ध्यर्थं प्रातः काले प्रधानशक्ति ध्यान आवाहन षोडश अभिषेक अलंकारणम् आचार्य मुखेन अहं करिष्ये श्री महापरमेश्वर देवताभ्यो नमो नमः फलसाराधकं पुष्पार्चकं निक्षिप्तः ओम